शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। आगर्थाविव सम्पृक्तौ आगर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। संतानार्थाय विधये स्वभुजादवतारिता संतानार्थाय विधये स्वभुजादावतारिता स्वभुजादवतारिता संतानार्थाय विधये स्वभुजादवतारिता संतानार्थाय विधये स्वभुजादवतारिता तेन धूर्जगतो गुर्वी सचिवेषु निचिक्षिपे तेन धूर्जगतो गुर्वी सचिवेषु निचिक्षिपे तेन धूर्जगतो गुर्वी सचिवेषु निचिक्षिपे संतानार्थाय विधये स्वभुजात् अवतारिता तेन भूः जगतः गुर्वी सचिवेषु निचिक्षिपे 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 नाम स्थापितवान् निचिक्षिपे कर्मणि, so it is in the karmani form, indirect form. So how should be the question? Kena nichikshipe, by kena nichikshipe, so the karma would be in prathama vibhakti here. kena nichikshipe तेन निचिक्षिपे तेन किं का निचिक्षिपे गुर्वी and this is a visheshanam. Dhuhu nichikshipe, धूः निचिक्षिपे कथं भूत धूः गुर्वी धूः निचिक्षिपे केषु केषु okay, keshu is also fine. केषु सचिवेषु निचिक्षिपे कस्य निचिक्षिपे जगतः Dhuhu is bharam or responsibility. So whose responsibility? Jagatah निच सा गुर्वी धूः कथं भूता पुनः गुर्वी धूः कथं भूता पुनः अवतारिता कस्मात् अवतारिता स्वभुजात् अवतारिता कस्यै निचिक्षिपे कस्मै निचिक्षिपे संतानार्थाय विधये संतानार्थाय will be the visheshana. संतानार्थाय विधये निचिक्षिपे. तो संतानार्थाय विधये स्वभुजात् अवतारिता गुरुवी धूः सचिवेषु तेन निचिक्षिपे.
संतानार्थाय विधये स्वभुजात् अवतारिता गुर्वी धूः तेन सचिवेषु निचिक्षिपे. जी अब जगतः जगतः धूः गुर्वी धूः जगतः गुर्वी धूः सचिवेषु तेन निचिक्षिपे. सो संतानार्थाय विधये विधिः नाम अनुष्ठानम्. So to perform a ritual or some anushtanam which is whose objective is santanam, santanarthaya, santana prayojanaya. So the prayojana or the objective of the ritual would be santanam. Okay, for such kind of an anushtanam, so what he had, if he had to do that anushtanam, he cannot be administering or delivering his duties as king. Okay, so what did he do? Swabhujat avatarita. So from his shoulders he removed the responsibility or the bhara of Gurvi Dhuhu. So that is also very heavy responsibility. Actually it is Dhuhu is weight, heavy weight we have to say, of what related to the lokas, that is the world. So what will be that weight responsibility? It is nothing but kingship. Okay, or the responsibilities as king. So he removed those responsibilities as king and kept it with his ministers. Sachiveshu nichikshipe. So kept those responsibilities, or else he bestowed those responsibilities upon ministers is what. Okay, so he had everything, but he did not have santanam, that is progeny. So for that first he had to in order to do something, some anushtanam, first he has to get rid of the responsibility. So he has to bestow that responsibility in competent people, so that Rajyam has to run, right? So for that he did. संतानार्थाय अकारांत पुंलिंग संतानार्थ शब्दस्य चतुर्थी विभक्ति एकवचनान्तं रूपं विधये इकारांत पुंलिंग विधि शब्दस्य चतुर्थी विभक्ति एकवचनान्तं रूपं भुजात् अकारांत पुंलिंग स्वभुज शब्दस्य पंचमे विभक्ति एकवचनान्तं रूपं अवतारिता आकारांत स्त्रीलिंग अवतारिता शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं तेन दकारांत पुंलिंग तच्छब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं धूः ऊकारांत स्त्रीलिंग it is mostly rephanta shabdah, dhur shabdah. रेफांत स्त्रीलिंग धूर शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं जगतः तकारांत पुंलिंग जगत् शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं पुंलिंग जगत् पुंलिंगं गुर्वी ईकारांत स्त्रीलिंग गुर्वी शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं सचिवेषु अकारांत पुंलिंग सचिव शब्दस्य सप्तमी विभक्ति बहुवचनान्तं रूपं निचिक्षिपे नी इत्युपसर्गपूर्वक क्षिप प्रेरणे धातोः कर्मणि लिटि प्रथम पुरुष एकवचनान्तं कर्मणि लिटि प्रथम पुरुष एकवचनान्तं सो संतानार्थाय संतानमेव अर्थः प्रयोजनं यस्य, so this is a बहुव्रीहि.
संतानार्थाय तस्मै संतानार्थाय स्वभुजात् स्वस्य भुजः स्वभुजः तस्मात् स्वभुजात्. Once recite the shloka. संतानार्थाय विधये स्वभुजादवतारिता तेन धूर्जगतो गुर्वी सचिवेषु निचिक्षिपे. अथाभ्यर्च्य विधातारं प्रयतौ पुत्रकाम्यया. अथाम्यर्च्य अथाभ्यर्च्य विधातारं प्रयतौ पुत्रकाम्यया. अथाभ्यर्च्य विधातारं प्रयतौ पुत्रकाम्यया. तौ दंपती वसिष्ठस्य गुरोर्जग्मतुराश्रमम्. तौ दंपती वसिष्ठस्य गुरोर्जग्मतुराश्रमम्. तौ दंपती वसिष्ठस्य गुरोर्जग्मतुराश्रमम्. अथाभ्यः अभ्यर्च्य विधातारं प्रयतौ पुत्रकाम्यया. तौ दंपती वसिष्ठस्य गुरोः जग्मतुः आश्रमम्. जग्मतुः जगाम जग्मतुः जग्मुः. जग्मतुः इति द्विवचनं. जग्मतुः कौ जग्मतुः तौ दंपती तौ दंपती जग्मतुः कथं भूतौ प्रयतौ तौ जग्मतुः कुत्र कम जग्मतुः आश्रमम्. आश्रमं जग्मतुः कस्य आश्रमं वसिष्ठस्य आश्रमं जग्मतुः. वसिष्ठः कः? विधातारं. विधातारं वसिष्ठस्य वसिष्ठस्य कस्य? गुरोः. वसिष्ठस्य गुरोः आश्रमं जग्मतुः. कया जग्मतुः? कया जग्मतुः पुत्रकाम्यया जग्मतुः. किं कृत्वा? विधातारम् अभ्यर्च्य जग्मतुः. कमभ्यर्च्य? विधातारम्. कमभ्यर्च्य विधातारम् अभ्यर्च्य. तदपि पुस्तकस्य पुत्रकाम्यया also goes into that only. So atha, okay, atha पुत्रकाम्यया विधातारम् अभ्यर्च्य प्रयतौ तौ दंपती गुरोः वसिष्ठस्य आश्रमं जग्मतुः. पुत्रकाम्यया अथ पुत्रकाम्यया विधातारम् अभ्यर्च्य प्रयतौ तौ दंपती गुरोः वसिष्ठस्य आश्रमं जग्मतुः. Right. So atha, after giving the responsibilities to the ministers, putrakamya, so with having the desire of the santanam or progeny, they first did archana, abhyarchya means archanam kritva.
So archana means puja. To whom? Vidhataram. To the Brahma. Brahma means the Chaturmukha Brahma. Abhyarchya. So they did the puja, and then tau dampati prayatau. So by doing archana they were purified, and thus purified tau dampati, the both, you know, the couple, guroho vasishthasya. So their guru was Rajaguru was Vasishtha Muni. So they started going to Vasishtha Muni's ashram. So here saying that Vidhataram Abhyarchya is said in Mantra Shastra that one of the sampradayas is to do archana to Chaturmukha Brahma for the sake of progeny. Sakhalu putrarthibhihi upasyate. Saha means what? Brahma. The Vidhata. Putrarthibhihi upasyate. So who want children, they do the upasana of Chaturmukha Brahma is what we know. This is something unique that we have seen. अथ अव्ययपदम् अभ्यर्च्य is also levantam avyayam. लेवन्त प्रत्ययान्त अव्ययम् विधातारम् ऋकारान्त पुंलिंग विधातृ शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं प्रयतौ अकारान्त पुंलिंग प्रयत शब्दस्य द्वितीया विभक्ति एकवचन प्रथमा विभक्ति द्विवचनान्तं रूपं पुत्रकाम्यया आकारान्त स्त्रीलिंग पुत्रकामा शब्दस्य तृतीया पुत्रकाम्या पुत्रकाम्या शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं तौ दकारान्त पुंलिंग तच्छब्दस्य प्रथमा विभक्ति द्विवचनान्तं रूपं दंपती ईकारान्त स्त्रीलिंग दंपती शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं वसिष्ठस्य अकारान्त पुंलिंग वसिष्ठ शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं गुरोः उकारान्त पुंलिंग गुरु शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं जग्मतुः कमलगतौ धातोः भूतानद्यतन परोक्षे लिटि लिटि भूतानद्यतन परोक्षे लिटि प्रथम पुरुष द्विवचनान्तं रूपं आश्रमम् अकारान्त पुंलिंग आश्रम शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं. Here we have putrakamya. पुत्रस्य काम काम्या इत्येव वक्तव्यम्. काम्यच्च पुत्रस्य काम्या पुत्रकाम्या. दंपति जाया च दंपति च जाया च पति च दंपति. So this is a very unique this thing. Okay. So here jaya cha patischa. So actually it should be jayapati. But here we get dam adesha dam iti nipata in the place of jaya. So jayapati will become dampati. So this is a dvandva samasa, but it is a special dvandva samasa wherein dam adesha, dam is nipata, then nipata. Nipata is nothing but you don't ask why, it just happens. So these are all like exceptions. So jaya cha patischa dampati, this is how you have to tell. जया च पतिश्च दंपति. Okay. That's it. Once recite the shloka. अथाभ्यर्च्य विधातारं प्रयतौ पुत्रकाम्यया तौ दंपती वसिष्ठस्य गुरोर्जग्मतुराश्रमम्.